स्क्रीन् दृश्यते। गतदिवसे यावत् वयं पठितवन्तः न ततः अग्रे चलामः। द्रोण्याः अत्र पञ्चमी विभक्तेः पञ्चमी विभक्तौ वाक्यानि सन्ति स्त्रीलिङ्गस्य। यथा द्रोणी द्रोण्याः जलं पतति, धेनोः दुग्धं निःसरति, चञ्चोः रोटिकाखण्डः पतति, छात्रायाः पुस्तकं स्वीकरोति। एवं प्रकारेण तो एतावत् वयं पठितवन्तः। हलन्तशब्दानां किञ्चित् जातमासीत् एकवचनं द्विवचनं बहुवचनं। यथा वणिज् इत्यस्य वणिक् वणिजौ वणिजः, सम्राट् सम्राज् सम्राट् सम्राजौ सम्राजः, महत् महान् महान्तौ महान्तः, राजन् इत्यस्य राजान् राजा राजानौ राजानः। एवं प्रकारेण एतेपि शब्दाः भवन्ति। अग्रे हलन्त स्त्रीलिङ्गशब्दाः, एते तु पुल्लिङ्गशब्दाः सन् न। अद्य वयं पश्यामः स्त्रीलिङ्गशब्दानां विषये। यथा अत्र त्वच्, वाच्, स्रज, सरित, विद्युत्, विपद, संपद, संसद, दिश, परिषद, आशिष, समिद, अप्सरस इत्युक्ते एतेपि सर्वेपि शब्दाः हलन्त स्त्रीलिङ्गशब्दाः सन्ति। समिद् इत्युक्ते किं? किं? समिद् इत्युक्ते किं? समिद् कुत्र कुत्र किं पृच्छति? क्रमशः अत्र सर्वेषां यथा नामानि त्वच्, त्वच् इत्यनेन त्वक् भवति खलु, त्वचा न, चर्म। वाच् इत्युक्ते वाणी न। स्रज भवति नाम तत्र स्रग्माला इति मूर्ध्नि इत्युक्ते शिरसि यत् कुसुमावलिः भवति तस्य कृते स्रज इति शब्दः भवति। कस्यापि ध्वनिः आगच्छति? म्यूट् कुर्यात् न। स्रज इत्युक्ते सृजति शोभाम् इत्यस्मिन् अङ्गे शोभां यः धारयति इत्युक्ते शिरमौर् वदति न, तो तथैव स्रज इत्यस्य मूलशब्दः भवति सृज्यते, गजरा पुष्पमाला न, यत् शिरसि स्थापयति। क्षम्यतां महोदय, जपमालायाः मुख्यमूर्तिः भवति किम्? तत्र किमस्ति, अत्र स्रज इत्यस्य सृज्यते सृज धातु क्विन् प्रत्ययः कृत्वा स्रज इत्यस्य निर्माणं भवति। अत्र माला हार न, यदि स्रज्वा इति भवति तदा रस्सी डोरी सूत्र इत्यस्मिन् विषयेपि भवति। तर्हि अग्रे यत्र वाक्यं भविष्यति तथानुगुणं वक्तुं शक्नुमः। यदि मालायाः वार्ता भवति चेत् तस्य विषये न, मूलरूपेण तु यथा अहम् उक्तवान् तत्र स्रज इत्यस्य माला विषये एव अस्ति, किन्तु इतोपि अत्र हार, रस्सी डोरी सूत्र इत्यर्थे अपि भवति। गजरा स्रज मूलरूपेण यत् अमरकोशे लिखितम् अस्ति तत् मूर्ध्नि धृत कुसुमावलिः। मूर्ध्नि इत्युक्ते शिरसि न, मस्तक में धारण किया हुआ फूल। तो मस्तक में क्या धारण करेंगे? नाम माला न। तो माल्यम माल सृजौ मूर्ध्नि केश मध्ये तु गर्भकः, प्रभष्टकं शिखालंबी पुरोन्यस्तं ललामकम्। आभरण विषये अस्ति यत्र नाम केवलं यदि विभिन्नाः धातवः भवन्ति तस्य
अर्थं भिन्न भिन्न वाक्य प्रकारेण भवति। यदि अग्रे तथा मालां जपति एवं किमपि आगच्छति न, तत्र स्रज् इत्यस्य प्रयोगः तदा तु यथा यथा भवती वदति तथा भविष्यति। सरित्, सरित् इत्युक्ते नदी। नदी, सरितापगा तटनी भवति खलु। विद्युत्, विद्युत् किमस्ति? बिजली। बिजली, बिजली किं? लाइट सम्प्रति तु न। इतोपि विपद, विपदा, संपद, संपदा, इतोपि संसद, संसद इत्युक्ते सभा, सभा नाम यत्र जनाः अथवा राजानः भवन् गच्छन्ति अथवा यत्र केऽपि गच्छन्ति यत्र वार्ता भवति इत्यादिकं सभा तु संसद इत्यस्य पर्यायवाची शब्दः। दिश, दिश इत्युक्ते किं? दिशा। अत्र दिशि भवम् इति तत्र दिश् भवति तस्यैव अस्ति। विषये परिषद, परिषद इत्युक्ते परिषद किं? परिषद अपि सभा, यथा संसद अस्ति तस्यैव पर्यायवाची शब्दः इति चिन्तयन्तु न। अब यथा दिश इत्यस्य विभिन्नाः अर्थाः भवन्ति, केवलं दिशा एव न भवति न। मूलरूपेण तु दिश इति दिक् भवति, तस्य दिक्, दिशा न। अत्र दिश इत्यस्य अर्थं संकेत करना, दिखलाना, प्रदर्शित करना न। एवं प्रकारेण दिश धातोः तत्र सौंपना, अर्पण करना, प्रदान करना, स्वीकार करना, देना इत्यादि। तत्र वाक्यं कीदृशम् अस्ति तथानुगुणं वयं किं भविष्यति इति तत्र चिन्तनं करिष्यामः। इतोपि अस्ति आशिष, आशिष इत्युक्ते आशीर्वाद। आशीर्वाद विषये आशिष। अग्रे अस्ति समिद्, समिद्, समिद् इत्युक्ते न जानामि महोदय। समिधा जानन्ति? समिधा किं भवति? हवन की लकड़ी। हवन की लकड़ी। हवन की लकड़ी समिधा। समिधा हवन केवलं लकड़ी एव न, यत् किमपि यत् हवन कर्तुं यत् या सामग्री अस्ति न, हवन सामग्री, हवन सामग्री, हवन सामग्री समिधा। अप्सरस्, अप्सरा। अप्सरा। अस्तु। तर्हि त्वच् इत्यस्य त्वक्, त्वचौ, त्वचः न। वाच्, वाक्, वाचौ, वाचः। सरित्, सरित्, सरितौ, सरितः। तडित्, तडित्, तडितौ, तडितः। महोदय तडित् किमर्थम्? तडित् किमर्थम्? बिजली। सम्यक् महोदय। तत्र चपला इत्यस्य पर्यायवाची शब्दः इति तडित् अस्ति। अग्रे पठितवन्तः न, तु बिजली यथा महोदय उक्तवान्, चपला विद्युत् न, तडित्। अस्तु। विपद, विपद, विपदौ, विपदः। अप्सरस्, अप्सराः, अप्सरसौ, अप्सरसः। अत्र बहुवचनम्
अन्तर्निर्देशः प्रातिपदिकम् अन्तर्निर्देशः इत्युक्ते कुत्र अन्त मूलरूपेण भवति न यथा दिशः अस्ति अथवा सरितः अस्ति किम् आसीत् एतस्य मूल प्रातिपदिकं नाम किम् अत्र सरित् सरित् न भवति अन्तर्निर्देशः तकारान्तः हाँ तकारान्तः दिशः दिश् प्रातिपदिकं दिश् अन्तर्निर्देशः शकारान्तः आशिषः आशिष अतः तु आसीत् एव अत्र पश्यन्तु सर्वमपि अत्र अस्ति न त्वक् वा तदेव अस्ति केवलं तस्य बहुवचने अत्र पश्यन्तु त्वचः वाचः सरितः तडितः विपदः अप्सरसः न अत्र बहुवचनरूपाणि अत्र तः समस्या न स्यात् वाचः इत्यस्य अन्तर्निर्देशः वाच् चकारान्त अन्तर्निर्देशः जकारान्तः स्रजः वाच् स्रजः अन्तर्निर्देशः जकारान्तः प्रातिपदिकं स्रज् आम् त्वचः अन्तर्निर्देशः चकारान्तः प्रातिपदिकं त्वच् अत्र वाच स्थाने वाक् भविष्यति यथा वाक् वाच् न वाक्वाणी विषये भवति खलु तर्हि यथा अत्र आसीत् कोऽपि वाज उक्तवती आसीत् न किम् उक्तवती आसीत् कोऽपि अत्र वाक् वाचौ वाचः किम् प्रातिपदिकं महोदय वाच् अस्ति वाच् प्रातिपदिक वाचौ वाक्यं प्रातिपदिकनाम तत्र तत्र तु प्रातिपदिकार्थ न प्रातिपदिकार्थे प्रथमा भवति आवश्यकं नास्ति यत् प्रातिपदिक प्रथमा विभक्तौ यदस्ति तदेव भवेत् तत्र वाचः मध्ये वाच एव प्रातिपदिकम् अत्र चकारान्त हलन्तरूपेण चकारान्त तर्हि वाक् इति प्रातिपदिक न कुर्मः तत्र तु लिखितं भवति प्रातिपदिकार्थ मात्रे प्रथमा भवति लिंग प्रातिपदिकार्थ लिंग मात्राधिक्ये परिमाण मात्राधिक्ये न परिमाण मात्रे केवलम् परिमाण मात्राधिक्ये अपि वचन मात्रे परिमाण मात्राधिक्ये भवति वचन मात्रे लिंग मात्राधिक्ये तत्र एवं भवति विपदः अन्तर्निर्देशः कः दकारान्तः प्रातिपदिका नाम किम् विपद् अस्तु संसदः अन्तर्निर्देशः दकारान्तः प्रातिपदिकं संसद आम् योषितः अन्तर्निर्देशः तकारान्तः प्रातिपदिकं योषित प्रातिपदिकं योषितां अर्थं जानन्ति योषितः इत्यस्य योषिति तत्र रामा वामा वामनेत्रा पुरंध्री न नारी भामिनी कामिनी योषा योषिता इत्यादि शब्दाः अबला महिला ललना प्रमदा रमणी वनिता दयिता इति सर्वेपि शब्दाः कान्ता युवतिः ते सर्वेपि शब्दाः अत्र योषितायाः नाम पर्यायवाची शब्दाः सन्ति संसदः सम्पदः संपद किं दकारान्तः आम् शोभनम्
परिषदः दकारान्त दकारान्त अन्तर्निर्देशः दकारान्तः प्रातिपदिकं परिषद परिषत् अस्तु आपदः दकारान्त आपद दकारान्त आपद प्रतिपदः दकारान्त प्रतिपद दकारान्त प्रतिपद आम् महोदय प्रतिपदस्य अर्थः तिथि रूपेण भविष्यति। हा प्रतिपदा यथा भवति न प्रतिपदा तिथिः प्रतिपदा एका आगच्छति न तत्र आम् महोदय। प्रथमायाः कृते हा प्रथमायाः कृते इतोपि तत्र मूलरूपेण तु तस्य कृते एव प्रयोगः भवति प्रतिपद्यते उपक्रम्यते अनया पक्षो मासो वा न मासे अथवा पक्षे यदा नवीनः किमपि प्रथमरूपेण आगच्छति तदेव भवति प्रतिपद तस्यैव भिन्ननाम अस्ति पर्वसन्धि अथवा पक्षान्त पौर्णमासी पूर्णिमा अथवा तत्र अमावास्यायाः परं न पूर्णिमा भवति पूर्णिमातिथेः परम् अथवा अमावास्यातिथेः परं प्रतिपदा हलन्ताः नपुंसकलिङ्गशब्दाः यथा जगत् हृद् कर्मन् पयस् धनुष मनस् हविस् सद्मन् यशस् तो जगत् इत्यस्य विषये तु सर्वेपि जानन्ति एव न जगत् इत्युक्ते किं भवति संसार संसारसागर न आम् हृद् इत्युक्ते हृदय अत्र हृद् इत्युक्ते हृदयः किं भविष्यति अन्यः कश्चित् हृदयः भवति आम् कर्मन् इत्युक्ते कर्म कर्म आम् कर्म अपि नाम नपुंसकलिङ्गे भवति पयस् इत्युक्ते दूध पयस् इत्युक्ते दुग्धम् आम् धनुष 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 अस्तु धनुष धनुषेव मनस् इत्युक्ते मन मन आम् हविष् इत्युक्ते हवन सामग्री आम् हवन सामग्री अत्र हविष् अस्ति मन्ये हवन सामग्री तु समिधा एव अभवत् न हवि इत्युक्ते यत् हवनं कर्तुं यत् तत्र स्वीकृत्य तत्र कुर्वन्ति तदेव भवति हवि न पूर्वं तु तत्र शाकल अथवा समिधा भवति सामग्री किन्तु यदा हवनं कुर्वन्ति तदा तस्य भिन्नसंज्ञा भवति हवि न तत्र नाम महोदय आहुति भवति किम् हा एवं कर्तुं शक्नुवन्ति आम् तदेव शायद खीर वगैरह की आहुति को कहते हैं क्या? मूलरूपेण तु घृतस्य हविष् इत्युक्ते घृतं यतोहि तत्र किमस्ति प्राचीनकाले पूर्वं घृतस्य आहुतिः एव भवति न अतः घृतं मन्ये एक निमेष अहं पश्यामि अविषेहितं कर्मणि यत् भविष्यम् आहुति एव भविष्यति यतोहि यत् तदेव अहम् उक्तवान् तस्मिन् शाकलसामग्रीं हविं यत् अत्र हविं न तत्र पूर्वं किम् आगतम् आसीत् समिधा न तु समिधां यत् स्वीकृत्य यज्ञकुण्डे अर्पयन्ति तदेव भवति हवि
न तस्य संज्ञा यथा महोदयः उक्तवान् आहुति आहुति इति भवितुं शक्नोति। किन्तु हविष् इत्यस्य यत् एकं हविष्यम् इति भवति घृतविषये अपि, अतः घृतमपि भवितुं शक्नोति, किन्तु मूलरूपेण आहुति इति जानीमः। सद्मन् घर आम्, सद्मन् इत्युक्ते गृहमेव। आम्। यशस् यश कीर्ति। आम्, कीर्तिः शोभा। अस्तु, तर्हि जगत् इत्यस्य वयं पश्यामः एकैकजनाः पठन्तु न, तदेव सम्यक् भविष्यति। अनुपमा महोदय पठतु। जगत जगत जगति जगन्ति। कर्मन् कर्म कर्मणि कर्माणि। पर्याप्तम्, एकमेव पर्याप्तम्, मनः एकमेव। मनसि हरि ओम्, हरि ओम्। जी। अन्येभ्यः अपि तु अवसरः देयः अस्ति न। धापूजी, जी महोदय। धापूजी भवती वदतु। मनः मनः मनांसि मनः मनस् मनांसि। भवत्याः मनः अत्र नास्ति मन्ये, पुनः एकवारं पठतु। मनस् मनः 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 मनांसि। मनः अथवा मन नहीं, मनसी भी तो है बीच में। तत्र मनः नहीं, मनः मनः मनसि मनांसि। उच्चारणम् एवं भवेत्, यदि कोऽपि लेखितुम् इच्छति तर्हि सः एवं न चिन्तयेत् मनसि होगा कि मनसि होगा, यतोहि अत्र मनसि इति वदन्ति। मनसि, मनः मनसि मनांसि अथवा मनांसि केचन उच्चारयन्ति। तर्हि यदा सप्तमी विभक्तिः आगमिष्यति तदा समस्या भविष्यति। सप्तमी विभक्तौ भवति मनसि, जगति, कर्मणि, धनुषि न, तदा किं करिष्यन्ति? तदा तु समस्या। एतदर्थम् उच्चारणं यद् दत्तमस्ति तथानुगुणं सम्यक् प्रकारेण भवेत्। उच्चारणं सम्यक् न भविष्यति। द्वितीयमन्यस्य एकवारं मम एकः शिक्षकः उक्तवान् यत् पश्यामि कः इदानीं शोधसमये एव, रिसर्च् काले एकवर्ष किं इतोपि पूर्वम्, इत्युक्ते मम 4-5 मासाः, तृतीय अथवा चतुर्थः मासः आसीत्। एकस्मिन् दिवसे एवम् अभवत्, सर्वेपि शोधार्थिनः आलेख लेखिष्यन्ति। तु के तत्र कानिचन शब्दान् उक्तवन्तः। तु एकम् उक्तवान् महोदयः आसीत् प्रचुर। तु मूलरूपेण भवति किं प्रचुर, ममापि स्मरणे आसीत्, किन्तु महोदयः उक्तवान् प्रचुर। अहं चिन्तितवान् प्रचुर एव भवति, प्रचुर लिखितवान्। एकं तु द्वितीयं यत् मम त्रुटिः आसीत्, द्वितीया त्रुटिः, तत्र अहम् आशीर्वाद मध्ये कृतवान् आसम्, तत्तु ममैव आसीत्। एकवारं मम मनसि आसीत्, किन्तु अहम् आशीर्वाद इति लिखितवान् आसम्, तत्र भवति आशीर्वाद। तु त्रुटिद्वयम् आसीत्। यदा महोदय उक्तवान्, अहम् उक्तवान् महोदय भवान् एव प्रचुर इति उक्तवान् आसीत्, तत्र मम कः दोषः न। तु तर्हि मम कथनस्य आशयः उच्चारणम् एवं न भवेत् यत् असम्यक् भवेत्। दृष्ट्वा पठन्ति चेत् का समस्या? मनः मनसि मनांसि। अर्चना महोदय। धनुः धनुषि धनूंषि। अग्रे कः अस्ति? पूजा महोदय। पयसि पयांसि।
अग्रे वदिष्यति नीरज महोदय। जी गुरुजी। सुप्थि सुप्थि सुपन्थानि। भवती सुपथि सुपथि एकवचनेऽपि तथैव उक्तवती, द्विवचनेऽपि तथैव उक्तवती। वह सुप्थि सुप्थि सुपन्थानि। अन्यः कः सम्यक् वदिष्यति? आपने गलत बोला। एस लक्ष्मी महोदय। सुपथि सुपथि सुपन्थानि। सुपथि सुपथि सुपन्थानि। दीप महोदय, दीप शाह महोदय। दीप शाह महोदय अथवा नीलाक्षी जी भवती वदतु। आम् महोदय। सुपथि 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 सुपन्थानि। इदानीमपि किञ्चित् परिष्कारस्य आवश्यकता अस्ति। नीलम महोदय भवती वदतु। नीलम महोदय अस्ति? आम् महोदय। सुपथि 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 सुपन्थानि। आम्, सुपथि एवं प्रकारेण वदेन् सुपथि सुपथि न, भेदः तावत् सम्यक् न भवति। सुपथि सुपथि सुपन्थानि। सुपथि इत्युक्ते सुपथिन् शोभनः मार्गः, पथ इत्युक्ते मार्गः न, एवमेव पथिकः भवति। तर्हि जगन्ति इति अस्ति, अन्तर्निर्देशः कः अस्ति अत्र? दकारान्त। न, तकारान्तः। जगत् भवति खलु? जगत् आम् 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 दकारान्त। प्रातिपदिक किम्? जगत् जगत्। अस्तु, अनुपमा जी वदतु। कर्माणि अन्तर्निर्देशः प्रातिपदिकम्। अन्तर्निर्देशः नकारान्तः प्रातिपदिकं कर्मन्। नकारान्तः कर्मन्। आम्, शोभनम्। नीरज महोदय वदतु। एक कर्माणि का ही बताएंगे गुरुजी। अरे अब कर्माणि का क्यों बताएंगे, आप आगे चलिए। मनांति का ये है सकारांत सकारांत और प्रतिपादिकम है मनस। मनस। जी। अस्तु, पूजा जी। पूजा सियोल। सकारांत प्रातिपदिक में धनुष। तनुष। धनुष न महोदय धनुष। धनुष अभिनेता यः अस्ति न? किं यः भारतस्य अभिनेता अस्ति धनुष। अभिनेता अस्ति, सिंगर अपि अस्ति, गायकः अपि अस्ति। तस्य एकं गीतं बहु कालपूर्वं वायरल जातम् आसीत्, कोलाबेरी। तत्र मिश्रितं गीतं। तत्र किमस्ति, तत्र षकारान्तस्य उच्चारणं सम्यक् करणीयम्। रेटुरषाणां मूर्धा, मूर्धन्य षकारः षकारः। जीवा को थोड़ी सी मोड़ेंगे और ऊपर की ओर करेंगे। नहीं तो धनुष दंतव्य सा बोल देंगे तो कहाँ से होगा? धनुष धनुष धनुष। तर्हि अत्र अन्तर्निर्देशः षकारान्तः प्रातिपदिकं धनुष। पयांसि पयांसि इत्यस्य एस लक्ष्मी महोदय। पयांसि पयांसि अन्तर्निर्देशः सकारः सकार प्रातिपदिकं पयस्। पयस्।
सुपन्थानि पयस् विषये एव भवत्याः जिज्ञासा आसीत् न? आम् जलमपि दुग्धमपि। आम्, अब यतोहि कोशे अपि अहमपि दृष्टवान्, कोशे अपि तथैव मिलति। तर्हि अहं तदेव एकवारम् इतोपि अहं वदामि किं किं तत्र चिन्तितवान् अहं प्रेषयिष्यामि समूहे, किन्तु यथा अत्र अस्ति कं पानीयं सलिलम् उदकं वारि वा शंबरं च ऊधस्य क्षीरं स्यात् दुग्धं स्तन्यं पयश्च पीयूषम्। एतत्तु अभवत् अमरकोशे अस्ति जलम्, आरम्भे अस्ति पयस् इत्युक्ते जलम्, अद्वितीयं दुग्धमपि अस्ति 1-10-3-2-1 इत्यस्मिन् तत्र जलम् अस्ति अपवारि वार सलिल कमल जल पयस कीलाल अमृत जीवन भुवन वन कबंध उदक पाथ पुष्कर सर्वतोमुख अंभस अर्णस तोय पानीय नीर क्षीर क्षीर अम्बु शंबर मेघ पुष्प घन रस कम। कम इत्युक्ते अपि जलं भवति न, कम इच्छति एवं वक्तुं शक्नुमः। तत् जलम् इच्छति, कम इच्छति, अत्र नाम द्व्यर्थी श्लेष वाक्यं यदा वक्तुम् इच्छामः तदा कम इत्यस्य प्रयोगं कर्तुं शक्नुमः। इत्युक्ते कोशस्य तदर्थम् अमरकोशस्य अध्ययनम् आवश्यकम्। इतोपि घृत अपि अस्ति न, जलस्य पर्यायवाची शब्दः इरा कुश विष इत्यादयः एते जलस्य पर्यायवाची शब्दाः सन्ति। इतोपि पयस् इत्यस्य दुग्धं भवति, तत्र दुग्ध क्षीर पयस् तत्तु शुष्कं करीषो स्त्री दुग्धं क्षीरं पयस् समम्। इतोपि एवमेव अन्यस्मिन् अपि कोशेऽपि तथैव दत्तम् अस्ति न। तावत् मन्ये मूलरूपेण अत्र व्युत्पत्तिः एव अस्य अस्ति पीयते न, तर्हि पीयते, जलमपि पीयते दुग्धमपि पीयते, तस्मादेव मूलरूपेण तत्र द्वयमपि आसीत्। अतः आप्टे महोदयस्य हिंदी संस्कृत कोशेऽपि तथैव अस्ति, दूधपि अस्ति जलमपि अस्ति। तो यत्र यथा निर्देशः, विवादित क्वेश्चन एवं नास्ति प्रश्नः न, यत् तत्र आगमिष्यति, मूलरूपेण यद् आगमिष्यति तथानुगुणं वयं तत्र कर्तुं शक्नुमः। अग्रे अस्ति सद्मानि। तर्हि कः अभवत् कः न अभवत्? अर्चना महोदय। अन्तर्निर्देशः नकारान्त प्रतिपदिकं सद्मन्। सद्मन्, हाँ, द्वितीयं ये सर्वेपि आगच्छन्ति एवं वदन्तु भवन्तः तत्र मध्ये यत् आगच्छति लिङ्क् आवेदनं पूरयितुं द्वितीयस्तरस्य पूरितवन्तः वा न सर्वेपि? जी मैंने भेज दिया है। नहीं, अहमपि। हाँ, तत्र किम अस्ति, एक जो मैंने द्वितीय स्तर का भेजा था समूह में कि इसको पूरा कर लीजिए, तो जो जो ना किए हों या जिनके पास लिंक मान लीजिए कि नीलाक्षी जी भवती तो द्वितीय समूहे एव अस्ति न, केवलं मम संस्कृतं न इत्यस्मिन्नेव। आं महोदय। हाँ, तर्हि एकवारं भवती सन्देशं प्रेषयतु, अथवा ये केऽपि अन्यस्मिन् समूहे सन्ति ते वदन्तु चेत् अहं लिङ्क् प्रेषयिष्यामि, पञ्जीकरणं कुर्वन्तु, तदा एव प्रमाणपत्रस्य कृते नाम भविष्यति। तर्हि पठन्ति चेत् प्रमाणपत्रमपि भवेत्। न अस्तु, इत्युक्ते आगच्छन्ति पठन्ति परीक्षाम् अपि मन्ये ददति, नापि ददति चेत् भवतां समस्या, किमर्थं न ददति न, तत्र भवन्तः अवश्यमेव परीक्षां लिखन्तु। तर्हि तदर्थं एक दो प्रश्न है। ये जो आप धन गम, ये जो धातु है
उसका लंग लकार में रूप कैसे चलेंगे? किम? जैसे आगच्छति हम लट लकार में बोलते हैं, हाँ, तो लंग लकार में हम कैसे बोले? आगच्छति, अगच्छत्, आग, तत्र आगच्छत्। आगच्छत। आम। अच्छा अच्छा, ठीक है। और एक दूसरी बात ये पूछनी थी कि तो ही तत्र आत्मनेपद और परस्मरी पद में धातुओं में क्या कोई चीज है जिसकी वजह से हम देख सकते हैं उसको, कि कैसे पता चलेगा कि आत्मनेपद की कौन सी धातु है और परस्मरी पद की कौन सी धातु है, या ये तो केवल अभ्यास करने से पता चल जाता है? अभ्यास, अभ्यासं अच्छा। करोतु अथवा नाम व्याकरण पुस्तकं तत्र निर्देशः भवति न। ये धातुएं उभयपदी हैं, ये धातुएं आत्मनेपदी में हैं, ये परस्मैपदी में। तो मूल रूपेण प्रायशः हम लोग जो सामान्य पढ़ते हैं तो वो परस्मैपदी में ही है, पाठ गम लेख इत्यादि ना। कुछ उभयपदी की भी है, तो बस उनको समझ लेना है कि कौन सी उभयपदी है। और आत्मनेपदी वाली तो हम लोग कुछ का अध्ययन कर ही चुके हैं, काफी काम भर का ना। वर्धते, एधते इत्यादि, जैसे वर्ध धातु हो गई, एध धातु हो गई, तो ये सब तो नित्य रूपेण परस्मैपदी धातवः सन्ति ना, केवल और केवल परस्मैपद। कुछ हैं जो उभयपदी हैं, तो उनको ध्यान से देख लेना है कि कौन कौन सी धातु में उभयपदी हैं। जी महोदय। तो बस ये सब तो विशेष व्याकरण का अध्ययन है, लेकिन परीक्षा आवत ही है। अतः कौन कौन सी है इनके लिए तो अध्ययन की ही आवश्यकता है। अध्ययन करके हम भी बता सकते हैं, और वही आपके लिए भी है कि आप भी अध्ययन करके ही समझ सकते हैं कौन सा। जी जी, धन्यवाद गुरुजी। यथा तत्र कथ धातुः उभयपदी भवति न। कथ धातुः कथयति अपि भवति, कथयते अपि भवति। तो इसके लिए इस प्रकार से कुछ शब्दों को जो प्रमुख प्रमुख है, कोई भी व्याकरण की पुस्तक ले लेंगे तो उसमें आपको मिल जाएगा, पीछे शब्द रूप धातु रूप दिए रहते हैं। या कुछ लोगों ने विशेष रूप से एक एक चैप्टर ही बना दिया है, तो उनमें वो लोग उन धातुओं को दिए रहते हैं। अब आपको क्या अधिक आवश्यक है न, इत्युक्ते नाम किं किं मूलरूपेण प्रायशः आगच्छति न तत्र वाक्येषु न अधिकतया प्रयोगः भवति, तर्हि तेषां तत्र वाक्यप्रयोगं कुर्मः। जी ठीक, धन्यवाद। अग्रे एतत्तु पूर्णमेव न अभवत्। अनुपमा महोदय वदतु अग्रे। तद्मन् अन्तर्निर्देशः नकारान्तः प्रातिपदिकं षट्मन्। अग्रे अपि महोदय अन्तर्निर्देशः नकारान्तः प्रातिपदिकं वर्मन्। वर्मन् इत्यस्य अर्थं जानन्ति? वर्मन् न महोदय। कवच। कवच, धन्यवाद। अन्तर्निर्देशः नकारान्तः प्रातिपदिकं दामनि। अन्तर्निर्देशः नकारान्तः प्रातिपदिकं दामन्। किं पुनः महोदय? पुनः पुनः वदतु नामानि इत्यस्य। नामानि। अन्तर्निर्देशः नकारान्तः प्रातिपदिकं नामन्। नाम, नाम सम्यक्। अग्रे नीलाक्षी जी वदिष्यति। दामानि अन्तर्निर्देशः नकारान्त प्रातिपदिकं दामन्। चक्षुंषि अन्तर्निर्देशः सकारान्त प्रातिपदिकं चक्षुष। सरांसि अन्तर्निर्देशः सकारान्त प्रातिपदिकं सरस्। तर्हि अत्र दामानि इति पठितवन्तः न। दामन् इत्यस्य अर्थः कः भवति?
बिजली एव हम्म? बिजली एव तु न भवति महोदय। आम् विद्युत् एव तत्र विद्युद्दाम इत्यादयः दामन् कामिनी अस्तु आम् चक्षुंसि सरांसि न अभवत् सत्रि प्रत्ययान्त पंचमी विभक्तिः पंचमी विभक्तौ त्रिषु लिंगेषु त्रिषु वचनेषु च रूपाणि सत्रि प्रत्ययान्त सत्रि प्रत्ययान्त नाम सत्रि प्रत्ययस्य रूपं वयं किञ्चित् पठितवन्तः पूर्वं चतुर्थी विभक्तौ तत्र पठते न पठद्भ्यां पठद्भ्यः एवमेव आसीत् चतुर्थी विभक्तौ अत्र पंचमी विभक्तौ वाक्यानि लिखितानि सन्ति कथं पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे च पुल्लिङ्गे यथा तत्र हलन्तरूपाणां प्रायशः समानमेव रूपाणि चलन्ति किञ्चित् एव यत्र कुत्रापि भेदः भवति अन्यथा तथा न भवति इत्युक्ते एकस्य शब्दरूपस्य वयं यथा पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे तत्र एकमपि रूपं यदि स्मरणं कुर्मः चेत् तत्र सर्वाणि अपि रूपाणि लेखितुं शक्नुमः केवलं यथा कर्मन् मूलशब्दः कर्मन् अस्ति केवलं तत्र लकारः कुत्र भवति न एवमेव किञ्चित् व्याकरणदृष्ट्या परिवर्तनं भवति अन्यथा तु न समानमेव तर्हि पंचमी विभक्तौ अत्र भविष्यति पठतः पठद्भ्यां पठद्भ्यः पठतः पठद्भ्यां पठद्भ्यः पठद् दकारान्त नाम दकार हलन्त पठद्भ्यां पठद्भ्यां पठद्भ्यः यतोहि तत्र पठत् इति भवति न तर्हि तस्य पठत् दकारान्त परिवर्तनम् अभवत् पठत् पठत् न यथा जगत् न किं नाम इतोपि एवमेव भवति तत्र तकारस्य यथा तृतीयवर्णे परिवर्तनं भवति न तथैव अत्रापि अस्ति व्याकरण नियमानुसारं तर्हि पठद्भ्यां पठद्भ्यः स्त्रीलिङ्गे तत्र मूलरूपेण तत्र किं भवति प्रातिपदिकं किं भवति तत्र स्त्रीलिङ्गे पठन्ति न पठन्ति आम् तर्हि तस्य पठन्ति अस्ति अतः नदी शब्दवत् एव चलिष्यति तर्हि पंचमी विभक्तौ किं पठन्त्याः पठन्तीभ्यां पठन्तीभ्यः स्त्रीलिङ्गे इत्युक्ते समस्या न स्यात् किञ्चित् तत्र ध्यानं दातव्यं भवति किन्तु पुल्लिङ्ग तृतीयातः आरभ्य तु नपुंसकलिङ्गे पुल्लिङ्गवदेव रूपाणि चलन्ति अतः अत्रापि ध्यानस्य आवश्यकता नास्ति कुत्र केवलं ध्यानं पश्यामः पुल्लिङ्गे एव पठतः पठद्भ्यां पठद्भ्यः पठतः यदि स्मरणे अस्ति चेत् सर्वमपि भविष्यति नपुंसकलिङ्गेपि पठतः पठद्भ्यां पठद्भ्यः एवं प्रकारेण रूपाणि चलिष्यन्ति सत्रि प्रत्ययान्त षष्ठी विभक्तिः षष्ठी विभक्तौ त्रिषु लिङ्गेषु त्रिषु वचनेषु रूपाणि अब यथा अत्र पुल्लिङ्गे अस्ति पठतः पठतोः पठतां यथा पूर्वमपि उक्तवान् आसं न अत्रापि पठतः एव आसीत् पुल्लिङ्गेपि नाम पंचमी विभक्तौ अपि षष्ठी विभक्तौ अपि यथा भगवान् इत्यस्य भगवत् तर्हि भगवतः इति भवति द्वितीया बहुवचने अपि पंचमी विभक्तौ षष्ठी विभक्तौ च एकवचने इत्युक्ते हलन्त शब्दानां स्थानत्रये इति प्रश्नं यदि टीजीटी परीक्षायाः केऽपि सज्जतां कुर्वन्ति अथवा पीजीटी परीक्षायां प्रष्टुं शक्नुवन्ति मम संज्ञाने नास्ति स्मरणे नास्ति यत्
पीजीटी परीक्षायाम् आगच्छति वा न आगच्छति, किन्तु एवं तु आगच्छति। यथा रमा इति शब्द, रमे रमे इति कतिवारम् आगतम् अस्ति रमा शब्दरूपे? कः वक्तुं शक्नोति? हस्तमुत्थापयेत् कोऽपि? दो बार अनुपमा महोदय वदति 2 बार न? अन्यः कश्चित्? महोदय त्रिवारम् आगच्छति। अच्छा, नीलाक्षी महोदय वदति वारत्रयम्। अन्यः? संबोधन मिला कि 4 बार। हाँ, संबोधन अपनी। हाँ, अर्चना महोदय वदति 4 बार। हाँ, किं? त्रिवारम्। ब्रह्मपाल महोदय अपि वदति 3 वारम्। अस्तु। नीलम महोदय? अहं चिन्तयामि 4 बार। चतुर्वारमेव। तत्र एवं न भवति संबोधन को मिलाकर कि संबोधन को हटाकर न? तत्र यतोहि प्रथमा द्वितीया विभक्तौ च रमे रमे इति भवति न? तदनन्तरं पुनः संबोधने हे रमे हे रमे हे रमाः। तर्हि रमे इति संबोधने तत्र हे आवश्यकं नास्ति। हे रमे जरूरी थोड़ी है हे नीलाक्षी अथवा यं किमपि कृत्वा हे नीलाक्षी, हे अर्चने एवं आवश्यकता नास्ति। हे भो अरे करके जरूरी नहीं है। बस वो आप उन शब्दों का मूल जो है उसको रख दीजिए, अपने आप वो हो जाते हैं। वो तो एक चिन्ह है समझाने के लिए केवल हिंदी में। तर्हि अत्र अग्रे तो मन्ये त्रुटि न भविष्यति न। अब आ गया पेपर में कितनी बार है तो 4 बार कर लेंगे आप लोग। ये आया भी है कई बार। एम प्रश्नः बहुवारम् आगतः अस्ति परीक्षायां। तर्हि एवमेव यदि आगच्छति भगवान अथवा विद्वान न, विद्वान इति शब्दे विदुषः कतिवारं प्रयोगः अभवत्? 2, 3, 4, 5 किं भविष्यति? कोऽपि हस्तं न उत्थापयिष्यति वा? तत्र विदुषः यथा हम इतः किंचित काल पूर्वमेव उक्तवान् न, नाम हलंत जितने भी शब्द रूप हैं, हलंत एकेपि शब्द रूपाणि सन्ति, सर्वत्रापि तत्र किं भवति? यथा प्रथम द्वितीया बहुवचने रूपम समानम, तथा च पंचमी विभक्तौ एकवचने, षष्ठी विभक्तौ एकवचने, मतलब 3 स्थान पर समान रूप रहेगा। यथा षष्ठ्यां भवति स्त्रीलिंगेषु न, यथा नदी इत्यस्य रूपं पश्यामः चेत् नद्याः पंचमी विभक्तौ एकवचनेपि, षष्ठी विभक्तौ एकवचने अपि। तथैव अत्र हलन्त शब्दरूपे अपि तथैव भवति। द्वितीया बहुवचन, पंचमी एकवचन और षष्ठी एकवचन, तीनों स्थान पे समान रूप रहेंगे। तो किसी का भी आ जाएगा नपुंसक, अरे पुल्लिंग, स्त्रीलिंग, नपुंसक लिंग किसी भी लिंगों में है, किंतु यदि वह हलंत शब्द हैं, हलंत इत्युक्ते व्यंजन अंत वाले शब्द रूप हैं, तो वह 3 रूप उसके समान रहेंगे। द्वितीया बहुवचन, पंचमी एकवचन और षष्ठी एकवचन। तर्हि अतः अत्रापि तथैव अस्ति। पठत् मूल शब्दः भवति पठत्, अतः अत्रापि षष्ठी विभक्तौ अपि पठतः अस्ति, अत्र पश्यन्तु पंचमी विभक्तौ अपि पठतः अस्ति न। तर्हि पठतः, पठतोः, पठताम्। स्त्रीलिंगे यथा तत्र स्त्रीलिंगे तु नदीवत् एव चलति, अतः पठन्त्याः, पठन्त्योः, पठन्तीनां न, नद्याः, नद्योः, नदीनां।
तर्हि पठन्त्याः पठन्त्योः पठन्ति न। नपुंसकलिङ्गे रूपं समानमेव, पठतः पठतोः पठताम्। अत्र नाम यथा पठतः बालकस्य चित्रं पश्यामि, पढ़ते हुए बालक का चित्र देखता हूँ न। तत्र बालकस्य मध्ये षष्ठी विभक्ति, अतः तस्य यः शत्रुप्रत्ययान्तः प्रयोगः भविष्यति तत्रापि षष्ठी विभक्तेः प्रयोगः षष्ठी विभक्तौ प्रयोगः भविष्यति। एवमेव सप्तमी विभक्तौ अपि सर्वत्र प्रायशः यत् इकारान्तयोजनं भवति, यथा जगत् जगति न, विद्वस् विदुषि, तर्हि पठत् पठति, पठति इति पुल्लिङ्ग शब्दरूपस्य नपुंसकलिङ्ग शब्दरूपे अपि सप्तमी विभक्तौ भवति। पठति पठतोः पठत्सु, स्त्रीलिङ्गे पठन्त्यां पठन्त्योः पठन्तीषु, यथा नद्यां नद्योः नदीषु, तथैव पठन्त्यां पठन्त्योः पठन्तीषु। नपुंसकलिङ्गे तथैव पठति पठतोः पठत्सु। अत्र मूलशब्दः इत्युक्ते नाम प्रातिपदिकरूपेण अत्र लिखितमस्ति। एतेषां किञ्चित् वयं पश्यामः, अथवा यदस्ति अग्रे वाक्यप्रयोगः अस्ति तर्हि श्वः द्रक्ष्यामः। इतोपि अग्रे श्वः एवमपि भवितुं शक्नोति यत् श्वः अवकाशः अपि भवितुं शक्नोति, यतोहि अहं परश्वः गमनीयमस्ति अन्यस्मिन् जनपदे, तर्हि पश्यामि यदि यथा समयः भविष्यति अहं समूहे सूचयिष्यामि। तावत् सुभाषितम् एतत् पश्यामः। प्रथमेनार्जिता विद्या, द्वितीयेनार्जितं धनं, तृतीयेनार्जितं पुण्यं, चतुर्थे किं करिष्यति। प्रथमेनार्जिता विद्या, न अर्जिता। प्रथमे इत्युक्ते प्रथमे चरणे, प्रथमे चरणे नाम तत्र मूल यथा वदन्ति 4 दिन की जिंदगी है ना। द्वितीयं 4 आश्रमाः अपि भवन्ति। इतोपि तत्र यथा ब्रह्मचर्याश्रम, गृहस्थाश्रम, इतोपि तृतीयः कः वानप्रस्थपूर्वं भवति, वानप्रस्थाश्रमः संन्यास। इतोपि एकः भेदः भवति, धर्म तथानुगुणमेव, तत्र धर्मार्थ काम मोक्ष इत्यादयः एवमेव अन्ये भवन्ति। तर्हि प्रथमेनार्जिता विद्या, प्रथमे आश्रमे न विद्यां न अधीतवान्, विद्यायाः अर्जनं न कृतवान्, चलतु। तथापि उक्तवान् भवतु चिन्ता नास्ति। द्वितीयेनार्जितं धनं, तर्हि विद्यायाः ब्रह्मचर्य आश्रमस्य परं किं भवति, सर्वेपि गृहस्थाश्रमे आगच्छन्ति स्म, तदनन्तरं रोजगार व्यवसाय विषये चिन्तयन्ति स्म न। प्रथमं तु 25 आयुपर्यन्तं केवलं नाम अध्ययनमेव, तदनन्तरमेव यत्किमपि भवति स्म। तृतीयेनार्जितं पुण्यं, तृतीये ब्रह्मपाल महोदय भवता ध्वनिः नागच्छति, अनावश्यकरूपेण किमपि अन्य ध्वनिः अतः म्यूट् भवतु। तृतीयेनार्जितं पुण्यं, तृतीये आश्रमे यः पुण्यं न अधीतवान्, आश्रमे इत्युक्ते यतोहि 100 मूलरूपेण 101 आयुः इति यथा उपनिषत्सु वर्णिता अस्ति,
एकशतम् आयुः भवति। तर्हि तथानुगुणं चत्वारः विभागं कृतवन्तः। आश्रमानुगुणं तु प्रथमे आश्रमे यः विद्यां न अर्जितवान्, द्वितीये गृहस्थाश्रमे यः धनं न अर्जितवान्, तृतीये नार्जितं पुण्यम। तृतीय आश्रमे कहते ने अब 60 साल के हो गए, अब ये रिटायर हो गए हैं, 65-70 के हो गए हैं, अब जाएं पुण्य दर्शन करें ना, घूमे टहलें। तो तृतीये नार्जितं पुण्यम, तृतीये आश्रमे पुण्यमपि न अर्जितवान् यः चतुर्थे किं करिष्यति। तर्हि चतुर्थे तु किमपि न तु विद्यायाः अध्ययनं कर्तुं शक्नोति, न तु धनं न तु पुण्यम। चारपाई पे पड़े हैं पता चला ना, सामर्थ्यमेव नास्ति। अतः अत्र भावानुवादः अपि अत्र लिखितः अस्ति। येन मनुष्येण प्रथमावस्थायां विद्या न अधिगता, द्वितीयायाम् अवस्थायां वित्तं न उपार्जितं, तृतीयायाम् अवस्थायां यशः न लब्धं, सः चतुर्थायाम् अवस्थायाम् इत्युक्ते वृद्धावस्थायां किं कर्तुं प्राप्तुं वा शक्नोति। इत्युक्ते न तु विद्यां प्राप्स्यति, न धनं प्राप्स्यति, न पुण्यं प्राप्स्यति। पुनः एवमेव प्राप्स्यति यत् पुनः अग्रिम जन्मनि अत्रैव पतिष्यति पुनः कीटादिरूपेण। अस्तु तर्हि शान्तिमन्त्रम् उक्त्वा वयं विरमामः। ओं सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। धन्यवादः। पुनर्मिलामः। नमो नमः। यदि अन्यस्य कस्यापि कोऽपि प्रश्नः अस्ति चेत् प्रष्टुं शक्नुवन्ति। यदि कस्मादपि कारणात् यस्मिन् कस्मिन्नपि दिवसे विलम्बः भवति चेत् भवन्तः साक्षात् सूचयितुं शक्नुवन्ति यत् महोदय आगच्छन्तु। प्रायशः तु मम कदापि न भवति, किन्तु यदा कदा एवं भवितुं शक्नोति कस्मादपि कारणात्।